हृदय कमल मध्ये राजितं निर्विकल्पं सदा सदखिल भेदातीतमेक स्वरूपं प्रकृति विकृति शून्यं नित्यमानंदमूर्तिं विमल परमहंसं रामकृष्णं भजामः विमल परमहंसं रामकृष्णं भजामः श्री रामकृष्णः चुनिलालम् अत्र गोपालः किमर्थं न आगच्छन्नस्ति? चुनिलालः तस्य आरोग्यं सम्यक् नास्ति। श्रीरामकृष्णः औषधं स्वीकुर्वन्नस्ति वा? श्रीरामकृष्णः अद्य स्टार् थियेटर् मध्ये चैतन्यलीलां द्रष्टुं कलकत्तां गन्तुमस्ति। महेन्द्रमुख्योपाध्यायः स्वशकटेन तं नयति। कुत्र उपविश्यते चेत् सम्यक् दृश्यते इत्यस्य विषये इदानीं वचनं प्रचलदस्ति। कश्चन भक्तः एकरूप्यकस्य सीट्तः सम्यक् दृश्यते। रामः सः किमर्थं तत्र उपविशेत्? अहम् एकस्मिन् बाक्स् मध्ये तम् उपवेशयामि। परमहंसः हसन्नस्ति। कश्चन भक्तः अस्मिन् नाटके वेश्याः अपि अभिनयन्ति। ताः चैतन्यदेवनितायीत्यादीनां पात्रं वहन्ति। श्रीरामकृष्णः भक्तान् ताः साक्षात् आनन्दमय्यः इत्येव पश्यामि। ताः चैतन्यदेवादीनां पात्रवहनं कुर्वन्ति चेत् तेन किं भवति? कृतकसीताफलं यथार्थसीताफलस्य उद्दीपनं जनयति। कदाचित् कोऽपि आङ्ग्लेयबालकः कमपि वृक्षम् अवलम्ब्य त्रिभङ्ग्यां स्थितवानासीत्। तत् दृष्ट्वा मयि अनुक्षणं कृष्णस्य उद्दीपनम् अभवत्। समाधिस्थः अभवम्। कदाचित् चैतन्यदेवः केनापि ग्रामीणमार्गेण गच्छति स्म। केनापि तस्य ग्रामस्य मृदा मृदङ्गं कुर्वन्ति इति उक्तम्। मृदङ्गशब्दश्रवणसमनन्तरमेव तस्मिन् सङ्कीर्तनस्य स्मरणम् आगत्य सः भावाविष्टः अभवत्। राधया मेघः वा मयूरः वा यदा दृश्यते स्म तदा तस्यां श्रीकृष्णस्य उद्दीपनं भूत्वा सा बाह्यज्ञानशून्या भवति स्म।